श्रीमहामृत्युञ्जय स्तोत्र विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जय स्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः। श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्ट समस्त मृत्यु शान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं च पाठे विनियोगः। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्व्यान्तः स्थितं मुद्रापाशमृगाक्षसूत्रविलसत् पाणिहिमांशुप्रभुं कोटिन्दुप्रगलत्सुधाप्लुततनुं हरादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने। त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन् हन् दः दः पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरव रूपेण धुनय धुनय कंपय विघ्नय विघ्नय
विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा इति मंत्रमात्रेण सर्वाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धने। त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन् हन् दः दः पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरव रूपेण धुनय धुनय कंपय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा इति मंत्रमात्रेण सर्वाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं
लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने। त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरव रूपेण धुनय धुनय कंपय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुंग फट स्वाहा इति मंत्रमात्रेण सर्वाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं
नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम् मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन् हन् दः दः पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरवरूपेण धुनय धुनय कंपय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुंग फट स्वाहा इति मंत्रमात्रेण सर्वाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम् मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने
त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन् हन् दः दः पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरव रूपेण धुनय धुनय कंपय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुंग फट स्वाहा इति मंत्रमात्रेण सर्वाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धने। त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन् हन् दः दः पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरव रूपेण धुनय धुनय कंपय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु
मोहय हुं फट् स्वाहा इति मन्त्रमात्रेण सर्वाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने। त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन् हन् दः दः पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरव रूपेण धुनय धुनय कंपय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा इति मन्त्रमात्रेण सर्वाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः
मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धने। त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन् हन् दः दः पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरव रूपेण धुनय धुनय कंपय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुंग फट स्वाहा इति मंत्रमात्रेण सर्वाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार
कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धने। त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरव रूपेण धुनय धुनय कंपय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुंग फट स्वाहा इति मंत्रमात्रेण सर्वाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धने। त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं
त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन् हन् दः दः पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरव रूपेण धुनय धुनय कंपय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुंग फट स्वाहा इति मंत्रमात्रेण सर्वाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धने। त्वातस्वगतः प्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः ॐ ह्रीं श्रीं ह्रौं ह्रैं हन् हन् दः दः पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महाभैरव भैरव रूपेण धुनय धुनय कंपय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुंग फट स्वाहा इति मंत्रमात्रेण सर्वाभीष्टो भवति।